गणपति स्तोत्रम्। प्रणम्य शिरसा देवन् गौरीपुत्रन् विनायकम्। भक्तावासं स्मरे नित्यन् आयुः कामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम्। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्। लम्बोदरं पञ्चमं च षष्ठं विकटमेव। सप्तमं विघ्नराजेन्द्रं दूर्विलां च अष्टमं तथा। नवमं बालचन्द्रं च दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशैतानि नामानि त्रिसन्ध्यन् यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभु। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गति। जपेद्गणपति स्तोत्रं षण्भिर्मासैः कलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशय। अष्टेभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः।